अथ 40 सर्गः। ततो रामः सुवेलाग्रम् योजनद्वयमण्डलम् उपारोहत्स सुग्रीवो हरियूथैः समन्वितः। स्थित्वा मुहूर्तम् तत्रैव दिशो दश विलोकयन् त्रिकूटशिखरे रम्ये निर्मिताम् विश्वकर्मणा ददर्श लङ्काम् सुन्यस्ताम् रम्यकाननशोभिताम्। तस्य गोपुरशृङ्गस्थम् राक्षसेन्द्रम् दुरासदम् श्वेतचामरपर्यन्तम् विजयच्छत्रशोभितम् रक्तचन्दनसंलिप्तम् रत्नाभरणभूषितम् नीलजीमूतसङ्काशम् हेमसञ्छादिताम्बरम् ऐरावतविषाणाग्रैरुत्कृष्टकिनवक्षसम् शशलोहितरागेण संवीतम् रक्तवाससा सन्ध्यातपेन सञ्छन्नम् मेघराशिमिवाम्बरे पश्यताम् वानरेन्द्राणाम् राघवस्यापि पश्यतः दर्शनाद्राक्षसेन्द्रस्य सुग्रीवः सहसोत्थितः क्रोधवेगेन संयुक्तः सत्त्वेन च बलेन च अचलाग्रादथोत्थाय पुप्लुवे गोपुरस्थले स्थित्वा मुहूर्तम् सम्प्रेक्ष्य निर्भयेनान्तरात्मना तृणीकृत्य च तद्रक्षः सोऽब्रवीत् परुषम् वचः लोकनाथस्य रामस्य सखा दासोऽस्मि राक्षस न मया मोक्ष्यसेऽद्य त्वम् पार्थिवेन्द्रस्य तेजसा इत्युक्त्वा सहसोत्पत्य पुप्लुवे तस्य चोपरि आकृष्य मुकुटम् चित्रम् पातयामास तद्भुवि समीक्ष्य तूर्णमायान्तम् बभाषेतम् निशाचरः सुग्रीवस्त्वम् परोक्षम् मे हीनग्रीवो भविष्यसि इत्युक्त्वोत्थाय तम् क्षिप्रम् बाहुभ्यामाक्षिपत्तले कन्दुवत्ससमुत्थाय बाहुभ्यामाक्षिपद्धरिः परस्परम् स्वेदविदिग्धगात्रौ परस्परम् शोणितरक्तदेहौ परस्परम् श्लिष्टनिरुद्धचेष्टौ परस्परम् शाल्मलिकिंशुकाविव मुष्टिप्रहारैश्च तलप्रहारैररत्निघातैश्च कराग्रघातैः तौ चक्रतुर्युद्धमसह्यरूपम् महाबलौ राक्षसवानरेन्द्रौ कृत्वा नियुद्धम् भृशमुग्रवेगौ कालम् चिरम् गोपुरवेदि मध्ये उत्क्षिप्य चोत्क्षिप्य विनम्य देहौ पादक्रमात् गोपुरवेदि लग्नौ अन्योन्यमापीड्य विलग्नदेहौ तौ पेततुः सालनिखातमध्ये उत्पेततुर्भूमितलम् स्पृशन्तौ स्थित्वा मुहूर्तम् त्वभिनिश्वसन्तौ आलिङ्ग्य चालिङ्ग्य च बाहुयोक्त्रैः संयोजयामास तु राहवेतौ संरम्भशिक्षाबलसम्प्रयुक्तौ सुचेरतुः सम्प्रति युद्धमार्गैः शार्दूलसिंहाविव जातदंष्ट्रौ गजेन्द्रपोताविव सम्प्रयुक्तौ संहत्य संवेद्य च तौ कराभ्याम् तौ पेततुर्वैयुगपद्धरायाम् उद्यम्य चान्योन्यमधिक्षिपन्तौ सञ्चक्रमाते बहुयुद्धमार्गे व्यायामशिक्षाबलसम्प्रयुक्तौ क्लमम् नतौ जग्मतुराशुवीरौ बाहूत्तमैर्वारणवारणाभैर्निवारयन्तौ परवारणाभौ चिरेण कालेन भृशम् प्रयुद्धौ सञ्चेरतुर्मण्डलमार्गमाशु तौ परस्परमासाद्य यत्तावन्योन्यसूदने मार्जाराविव भक्षार्थे वतस्थाते मुहुर्मुहुः मण्डलानि विचित्राणि स्थानानि विविधानि च गोमूत्रकाणि चित्राणि गतप्रत्यागतानि च तिरश्चीनगतान्येव तथा वक्रगतानि च परिमोक्षम् प्रहाराणाम् वर्जनम् परिधावनम् अभिद्रवणमाप्लावमवस्थानम् सविग्रहम् परावृत्तमपावृत्तमपद्रुतमपप्लुतम् उपन्यस्तमपन्यस्तम् युद्धमार्गविशारदौ तौ विचेरतुरन्योन्यम् वानरेन्द्रश्च रावणः एतस्मिन्नन्तरे रक्षो मायाबलमथात्मनः आरब्धुमुपसम्पेदे ज्ञात्वा तम् वानराधिपः उत्पपात तदाकाशम् जितकाशी जितक्लमः
रावणस्थित एवात्र हरिराजेन वञ्चितः अथ हरिवरनाथः प्राप्तसङ्ग्रामकीर्तिः निशिचरपतिमाजौ योजयित्वा श्रमेण गगनमतिविशालम् लङ्घयित्वार्कसूनुः हरिगणबलमध्ये रामपार्श्वम् जगाम इति सवितृसूनुस्तत्र तत्कर्म कृत्वा पवनगतिरनीकम् प्राविशत् सम्प्रहृष्टः रघुवर नृपसूनोर्वर्धयन् युद्धहर्षम् तरुमृगगणमुख्यैः पूज्यमानो हरीन्द्रः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 40 सर्गः।